शिवाय गुरवे नमः। अथातः पञ्चाङ्गरुद्राणाम् ओङ्कारमन्त्रसंयुक्तम् नित्यम् ध्यायन्ति योगिनः। कामदम् मोक्षदम् तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। महादेवम् महात्मानम् महापातकनाशनम् महापापहरम् वन्दे मकाराय नमो नमः। शिवम् शान्तम् जगन्नाथम् लोकानुग्रहकारणम् शिवमेकम् परम् वन्दे शिकाराय नमो नमः। वाहनम् वृषभो यस्य वासुकी कण्ठभूषणम् वामे शक्तिधरम् वन्दे वकाराय नमो नमः। यत्र कुत्र स्थितम् देवम् सर्वव्यापिनमीश्वरम् यल्लिङ्गम् पूजयेन्नित्यम् यकाराय नमो नमः।